तस्मै श्री गुरुमूर्तये नमः दक्षिणामूर्तये। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे। इच्छया सर्वभावत्वम् अनेकात्मत्वमेव च नात्र स्वात्मविकारेण जनयेद भावमण्डलम्। एतावता मीमांसितं यत् परमेश्वरे विकारित्वं नास्ति, परिणामित्वं नास्ति, और तत्र परिणामित्वे सति यथा वादिभिः आशंकितं यत् एकस्मिन् सर्वव्यापकत्वे सति एकस्मिन् स्थले शिवस्य यत् अर्चत्वं भवति, यत् शिवस्य विग्रहस्य उपरि हस्तमपि न देयं, यत्र तस्यैव परिणामः पृथिव्यादौ पादप्रहारः निश्चीवनादिकं क्रियते, तेन बहु अनवस्थादोषः स्यात्। अनवस्थादोषाः तेन व्यवहारोच्छेदः स्यात्, बन्धमोक्षव्यवस्थापि न स्यात्। गुरुशास्त्र और इत्यादीनां वैयर्थ्यं स्यात्। तत्सर्वम् अनर्थसरणिः एकस्मिन्नेव किं तर्केण अपास्ता सोमानन्दपादेन कथम् इच्छा सर्वभावत्वम् अनेकात्मत्वमेव च नात्र स्वात्मविकारेण जनयेद भावमण्डलम्। स्वात्मविकारेण भावमण्डलं न उत्पादयति, किन्तु इच्छया उत्पादयति। इच्छाशक्तिम् अवलम्ब्य भगवान् शिवः स्वात्मानं संसाराद्याकारेण विग्रहवान् भवति। अस्य स्फुरत्तावादः यदि पुरा अस्माभिः स्वयं स्वात्मानम् एवं भूताः अन्तानन्दस्फुरत्ता जयति जगति सा शाङ्करी स्पन्दशक्तिः। स्पन्दकारिकायाः मङ्गलाचरणे अस्य स्फुरत्ता इति नाम स्फुरत्ता जयति जगति सा शाङ्करी स्पन्दशक्ति। अन्यत्र अग्रे वक्ष्यति योगिभिः योगिवत्यथा। अत्रैव पूर्वमागतं योगिवत् अत्र वर्तते। महायोगी वय क्षीरमाया प्रकृतिवतो यावतश्चैव यावती शिवस्य तादृगात्मत्वम् उत्पद्येतात्र योगिवत् इति। यथा योगिनः स्व इच्छया कायनिर्माणं काव्यूहादिनिर्माणं कुर्वन्ति, तद्वत् एव शिवः स्फुरत्ता यत् किं वर्तते द्वितीये बीजस्यान्तरिवङ्कुरो जगदिदं प्राङ् निर्विकल्पं पुनः माया चित्रीकृतं मायावीव विजृम्भयति अपि महायोगी वयः स्वेच्छया नाम इच्छाशक्ति अवलम्ब्य स्वेच्छया महायोगी वयः योगिनः यदा ये अस्मिन् एकः नाथ संप्रदाये एका आख्यायिका वर्तते। ये समाधिस्था भगवान् गोरक्षनाथः एकवारं तन्द्रालुरभूत्। निद्रालुरभूत्। अच्छा, निद्रावस्थायां तस्य यत् स्फुरितं विश्ववैचित्र्यं तत् वस्तुतः सञ्जातः। यतः ईश्वरः परमेश्वरः सत्यसङ्कल्पः, तस्य स्वप्नादिकं मोघं न याति। स तदानीं निद्रालुः भगवान् गोरक्षनाथः यदानीं निद्रालुः अभूत्, तदानीमेव तस्य खट्त्रिंशत्तत्त्वात्मकं भूतभौतात्मकं प्रपञ्चं तस्य तन्द्रावस्थायां सङ्कल्पेन स्फुरितम्। सत्यसङ्कल्पः एवमेव महायोगी इति तत्र साम्यं वर्तते। योगी गोरक्षनाथ प्रसंगे एवं काचित् आख्यायिका वर्तते। तदैव महायोगी वा परमशिवः स्वेच्छया एवं स्वात्मानं विश्वादि आकारेण स्फारयति। तत्र परिणामादिकं न आशङ्कनीयम् इति वादिनः कल्पना निरस्ता। नो चेत् परिणामे एव उच्चावचत्वं भवति, परिणामे एव उच्चावचत्वं विकारित्वं वा भवति, अन्यथा नहि। नाना सैन्य शरीरे यथा न योगिनः सामनन्तर्ये तथा भूतात्मता यथा न योगिनोऽस्तिह नाना सैन्य शरीरे
यथा एकस्मिन् सेना इत्यस्मिन् हय पदातयः रथ वाजी इत्यादीनां व्यूहः भवति तद्वत् योगिनां स्वात्मनः तद्वत् योगिनां तद्वत् स्थितिः न भवति यथा न योगिनोऽस्ति नाना सैन्यशरीरके तेषु शरीरेषु भिन्नत्वं भवति एकस्यैव सेनापतेः तत् व्यूहमात्रं भवति तत्र स तु वास्तविक वस्तुतः तत्तदाकारेण तत् आकारं न बिभ्रति सेनापतिः राजा वा स्वात्मनः अतएव योगिनां और सेनानीनां तत् सैन्यशरीरकैः भेदः वर्तते विभागस्तद्वदीशस्य मध्योत्कृष्टनिकृष्टकैः भावैर्नासि विभेदत्वम् अथवाम्बुवीचवत् तद्वत् ईश्वरस्य भावैः मध्ये उत्कृष्ट निकृष्टे यथा सैनिकेषु केचन अधिकारिणः भवन्ति केचन मध्यवर्तिनः भवन्ति केचन अधमाः भवन्ति निकृष्टाः भवन्ति तद्वत् तत् व्यवहारः तद्वत् ईशस्य व्यवहारः भावैर्नास्ति विभेदत्वम् अथवा अम्बुधिवीचवत् यथा तरङ्गादयः तरङ्गः समुद्रात् पृथक् न सन्ति तद्वत् ईश्वरः तत्तदाकारं बिभ्रन् तेभ्यः पार्थक्यं न आमृशति तत्र वीचित्वमापन्नं न जलं जलमुच्यते न च तत्राम्बुरूपस्य वीचिकाले विनाशिता तत्र जलं वीचिः सर्वजन तरङ्गम् एव जानाति जलम् इति न भवति न च तत्र अम्बुरूपस्य न जलं जलमुच्यते इति नाम कि तस्य जल इति संज्ञा न भवति जलं न भवति यथा न योगिनो अच्छा निश्चलत्वेपि जलं वीचित्वे जलमेव तत् वीचिविशिष्टं चेत् तन्नैश्चल्य विशेषकं केवलं तत्र गमनादि और स्थितिः नैश्चल्य सामान्यात् एव तत्र भेदः भवति वीचि तरंग जलम् इति व्यवहाराणां यथा न योगिनो नाना सैन्यशरीरकैर्गज किंचित नाना गजरथ तुरगपदादिरूपैरवस्थितस्य आत्मविभागः परमेश्वरस्य मध्योत्कृष्ट निकृष्टकैः देवमनुष्यतिर्यगादिरूपैर्विभेदः सर्वशक्तिबोधमात्ररूपस्य एकत्वनियमात् सेनादिवत् तत्र परमेश्वरस्य व्यवहारः न भवति अथवा अत्यन्तप्रसिद्धोऽयं दृष्टान्तः अस्मादपि सरलतरं दृष्टान्तं योजयति दार्ष्टान्तिके यथा अम्बुदैर्तरङ्गाणां चैक्येऽपि व्यवहारः भेदः तथा शिवस्य विश्वस्य च तत्र हि व्यवहारो वीचितां प्राप्तुं जलं च जलमित्युच्यते न च तत्र वीचिरूपे जलता विनष्टा तथा हि एवं सति जगदाद्याकारेण विप्रतः आकारं विप्रतः शिवस्य शिवत्वं यावत्तु सर्वदैव अनुगतं भवति तथा हि निश्चलत्वे जलवीचित्वे च जलमेव जलविशेषत्वाद्वीचेः अथ जलं तद्वीचित्वाविशिष्टं न जलमात्रं तदेतत्तु वीचितावशिष्टत्वेपि न क्षतिर्जलस्य तावद् अवस्थ्यात् वीचिविशिष्टत्वे जलत्वाभावो निश्चलत्वविशिष्टेऽपि जलता न स्यात् एवं भावरूपेऽपि शिवता स्थितैव स्पष्टम् अतएव परेच्छातो न जडत्वमवस्थितं पृथिव्यादि तत्त्वगणे जडत्वं चेत् प्रतीयते न तथा जडता क्वापि तथाग्नेः सुविचारितः वर्णयिष्यामि एवात्र न च सा अवयवः क्वचिदस्तीह वक्ष्यामः एतदप्यग्रतः स्फुटम् इतः परम् अस्माभिः वादिना आशङ्क्यते परेच्छातो न जडत्वम् अवस्थितं जडत्वं नाम शैवागमे न भवति जडशक्तिरेव भवति तस्य तत् चित्शक्तिः चेतनारूपा जडशक्तिर्जडात्मिका इति विवेचनावसरे उक्तम् अनेन भासुरानन्दनाथेन उभयोः जडशक्तिरपि शक्तिरेव आपाततः अतः जडत्वम् अज्ञत्वा अतज्ञत्वम् अज्ञत्वा तद्ज्ञत्वम् अतद्ज्ञत्वं नाम नास्ति किमपि सर्वत्र चैतन्यस्यैव सत्ता भवति इति अजडप्रमात्रसिद्धि इत्यस्मिन् ग्रन्थे अनेनैव टीका वृत्तिकारेण उपदेवाचार्येण सुष्ठुतया प्रतिपादितम् अस्ति
पृथिव्यादि तत्त्वगणे जडत्वं चेत् प्रतीयते, तो प्रतीतिः तु जडस्यैव भवति। पृथिव्यादीनां तत्त्वगणे जडत्वं स्पष्टं प्रतीयते। पृथ्वी न तु स्वात्मानं जानाति न तु अन्यान् जानाति, न तथा जडता क्वापि तथाग्रे सुविचारते। वर्णयिष्यामः एवात्र न च सावयवः क्वचित्। अनेन पृथिव्यादि परिमिते अवच्छिन्ने स्थले शिवस्य व्याप्तिः भवितुं न शक्नोति। शिवस्तु चिदात्मकः, सो पृथिव्यादि कथं व्याप्तः? तो इतः परम् अग्रे अग्रे वक्ष्यते। विवेचनं क्रियते। एवम्। स्वेच्छातो भावरूपत्वे पराधीना कुतस्थितिः, क्षीरवद् यदि वोच्येत पराधीनं जडं भवेत्। यदि स्वेच्छया भगवान् महायोगी वयः स्वेच्छया, महायोगी इव अत्र महायोगी योगी महायोगी इत्यनयोर्भेदः ईश्वर प्रतिविज्ञा वृत्ति इत्यस्य अन्तिमे अध्याये विशिष्य प्रतिपादितं मनेन उत्पलादेवाचार्यस्य अत्र वृत्तिः नास्ति। तो महायोगी वयः स्वेच्छया स्वात्मानं परिणमति न परिणमति, किन्तु जगदाद्याकारं बिभ्रति। तत्र स्वेच्छानां पराधीनत्वं नास्ति। यदि पराधीना कुतः स्थितिः न क्वापि इत्यर्थः। क्षीरवत् यदि वा उच्येत पराधीनं जडं मदि। यदि क्षीरवत् परिणामः भवति, क्षीरस्य दधियादिरूपेण परिणामः भवति, तत्र एत एव दिशा शोध्यं शुद्धन्यूनादिदूषणं। तत्र पूर्वं यत् मूत्रादि उदाहरणं वर्तते तत्र सोमानन्दस्य नास्ति। सोमानन्दस्य ये अत्र ये प्रत्यवस्थिताः यदि विकारित्वे ये शुद्ध न्यूनादिदूषणं भविष्यति, तत्र क्षीरं पीत्वा क्षीरं शुद्धं पीत्वा मूत्रादि नितराम् अशुद्धं परिणामः भवति इति दूषणं तर्ह्येव आयाति यदि परिणामित्वं स्वीक्रियते। परिणामित्वे सति विकारित्वे सति तत्र पराधीनं भविष्यति, जडम् अपि भविष्यति। और एवं यदि विकारे कश्चित् विकार परंपरायां कश्चित् अंशः अधिकं शुद्धं कश्चित् न्यूनं शुद्धम्, एवं शुद्धादिषु न्यूनादिदूषणं भविष्यति। एवं सति पराधीनता जडता इति दोषमापद्येत शिवे, तद् नैष्टम् अस्माकम् अभगने स्वस्वरूपत्वे शुद्ध पतद्ग्राहिके हेमत्वं मुकुटादिके स्थितमेव न हेम्नोस्य कदाचित् अस्ति भेदता। पतद्ग्राही नाम पीकदान इति उर्दू भाषायां कथ्यते। यस्मिन् निष्ठीवनम् इत्यादिकं संगृह्यते महतां राजकल्पानां भवति स्म। पतद्ग्राहेऽपि हेमत्वं मकुटादिषु अपि हेमत्वं भवति। एकस्मिन् निष्ठीयते तर्हि हेमे न्यूनता न समायाति। मुकुटादिके उत्तमाङ्गे स्थाप्यते तर्हि एव तस्य हेमत्वे कश्चित् वैशिष्ट्यं न भवति। स्थितमेव न हेमनोस्य कदाचित् अस्ति भेदता। चाण्डाल सद्मगो वह्निर्वह्निरिति लिख्यते। अत्र अपरः दृष्टान्तः दीयते। ये चाण्डाल सद्मगो वह्निर्न वह्निरिति कथ्यते, तथैव स्यात् तथोच्येत वह्ने संस्कारचोदना शास्यते वर्णत कस्मात् कार्यार्थं कार्यमेव च। अत्र अपरः दृष्टान्तवादी प्रस्तौति चाण्डाल सद्मगो वदति। चाण्डालस्य गृहे या वह्निर्भवति तस्य वह्नि एव संज्ञा न भवति। वह्नि इति नामधेयः श्रौताग्निः, श्रोत्रियागारात् अग्न्याधानो वह्निः आदीयते। चण्डालानां गृहे अपि अग्निः प्रज्वाल्यते, तत्र रन्धनादिकं क्रिया भवति, किन्तु तथा आहरणाय अयोग्यत्वात् तत्रस्य वह्निः इति संज्ञा न भवति। तत्र वह्निः इति संस्कार तथैव स्यात् अथोच्येत वह्ने संस्कारचोदना शास्त्रेषु वर्णिता कस्मात् कार्यार्थं कार्यमेव च। पुरा श्रोत्रियाणां गृहे यत् वसन्तो ब्राह्मणाः अग्निनागदैत अस्याम् एव रन्धनादिकम् अस्मादेव भवति स्म। चूडायां या वह्निः स्थाप्यते गार्हस्थ्याग्निः स्थालीपुलाकाय, तच्च अस्मादेव आहितात् अग्नेः आहृत्य तत्र प्रज्वालनीयं भवति स्म। चण्डालानां गृहे एवं न भवति, तु तस्य वह्निः इति संज्ञा न भवति। न स्वरूपविभागोऽत्र यथा तस्य व्यवस्थते संज्ञा करणमात्रं तद् व्यवहाराय कल्पते। अत्र तत्र भेदः तु नास्ति।
एवं खण्डालसद्मगा वह्नि अपि वह्निरेव, और अन्यदेव। शास्त्रेषु वर्णिता या वह्नि सा च वर्णी एव। अतः उच्चावचेषु भावेषु स्थिताः शिवः शिवत्वं यावत्तु न व्यभिचरति, गुडपिण्डस्यैव मधुरतां न मुञ्चन्ति। यतः इक्षुविकाराणि इक्षुसारम् आरभ्य गुडपिण्डं पर्यन्तं माधुर्यं सर्वत्र वरीवर्ति। इक्षुसारेऽपि सिकतायाम् अपि और तस्य गुडपिण्डादौ अपि तत् विकारसरण्यां गुडपिण्डस्य यद् माधुर्यं भवति तत्र इक्षुसारेऽपि भवति। एवमेव शिवतत्त्वे यावत् शिवत्वं तत् पृथिव्यादेः रूपं बिभ्रतः शिवस्यपि शिवत्वं भवति। व्यवहारोऽप्यविद्यानो तथा त्वेन ईश्वरस्थितिः तेनैव वा तथा च सर्वत्रैक्ये संसारव्यवहाराय संज्ञामात्रं तत् कल्पितं भवति। व्यवहारोऽप्यविद्यानो तथा त्वेन ईश्वरस्थितिः तेनैव वा तथा कृप्तस्तथा तदनुवर्तनं न तत्स्वरूपभेदाय शास्त्रं यद्व्यवहारकं तेनैव न तत्स्वरूपभेदाय शास्त्रं यद्व्यवहारकं हेमपिण्डे हेमतैव स्यात् न युज्येत मुकुटादिके। यदि केवलं व्यवहाराय एव तद्भेदं भवति, यत् पदग्राही सम्बन्धी हेम्नः कश्चित् अवरत्वं भवति, उत्तमाङ्गे स्थिता मकुटादौ किञ्चित् वैशिष्ट्यं भवति, तत् केवलं व्यवहाराय एव भवति और तत् स्वरूपभेदाय तत्र नास्ति। युज्यते भोक्तुमेतत्तद् अनित्यत्वं च तथा स्थितं। तथैव येषाम् अनित्यत्वादि व्यवस्था यद् भवति तत्र तत्त्वादिषु तत् एवमेव व्यवस्था युज्यते वक्तुमेतत्तद् अनित्यत्वं च यत् स्थितं सत्कृतौ तद् विनिर्णेयं या च उल्लङ्घन चोदना। सत्कृतौ तद् विनिर्णेयं नियमानुप्रवेशाय शिवे चोल्लङ्घनेन किम्। भेदश्च जगद्रूपे युज्येत वक्तुं यदि हेमपिण्ड एव हेमता स्यात् न तु मुकुटादौ एव इदानीं वादी कथयति एवकारो हेमपिण्डस्य अनन्तरं द्रष्टव्याः यच्च भावानां नाशित्वात् तदात्मनः शिवतत्त्वस्य नाशित्वं चोद्यत्वेन स्मृतं तत् सर्वकार्यवाद समर्थनात् तत्कार्य सांख्यादीनां यत् सत्कार्यवादः तस्य समर्थनात् तत् अग्रे वादिनः एवं अत्र स्वपक्षः स्थाप्यते। यच्च पादलङ्घन निष्ठीवनादि सर्वत्रात्मनि शिवे परिहारत्वेन चोदितं तत्तदात्मक नियति शक्तिकृत नियमरूप धर्मानुप्रवेश फलसंसार व्यवहार संपादनाय पादलङ्घनं निष्ठीवनं यद् पृथ्वी इत्यादि आकारेण परिणतः शिवः पादलङ्घनेन तस्य अपचारः स्यात्, शिवापचारः स्यात्, निष्ठीवनेन अपि शिवापचारः स्यात्। सर्वत्रात्मनि शिवे परिहार्यत्वेन च शिवे तु सर्वात्म भावेन व्यवस्थितः शिवः शिवे तत् पादलङ्घनादिकं न करणीयम्। अस्य एका युक्तिः अतीव शोभनं भवति। पुरा एव प्रोक्तं नमस्कार नमः शक्त्या तदात्मने अस्य वृत्ति इत्यस्मिन् लिखितं यत् करपादादिभिः नमस्क्रिया क्रियते शिरसा प्रविभावः क्रियते तस्यापि शिवात्मकत्वं तस्यापि शिवात्मक अस्य समाधानं पूर्वम् एकवारं कृतं प्रथमे आह्निके। तत्र गोस्वामी तुलसीदास महाभागाः कथयन्ति यत् सियाराममय सब जग जानी करौ प्रणाम जूरि जुग जानी सर्वं जगतीं शिवाराममयम् अवलोकयन् अहं दोर्भ्यां करयोः संयोजने नमस्करोमि। तत्र एवं करयोः एव सीताराममयत्वम् अनेन उपेक्षितं, किन्तु अत्र असौ कथयति कि शिवाराममयत्वं करेपि वर्तते। शिरसा यत् अवनतिः भवति तस्यापि तत्रापि तस्यापि शिवमयत्वं वर्तते। अतः शिवे शुद्धे शिवे सर्वव्यापके सर्वात्मभूते नन्त्रिनम्यभावः उत्कृष्टत्वापकृष्टत्व तारतम्यः नास्त्येव स्वभावः। तत् केवलं व्यवहाराय क्रियते। यथा व्यवहारे सर्वत्र वसुन्धरा शुद्धा यत्र लेपो न विद्यते। वैदिकेषु एवं प्रथा वर्तते यत् वसुन्धरा सर्वत्र शुद्धा मन्यते।
किन्तु यत्र लेपः भवति तत्रैव उच्छिष्टानुच्छिष्ट व्यवहारः भवति। यथा चुल्लिकादौ भोजनादौ यत्र उपलेपनं क्रियते तत्रैव उच्छिष्टं भवति, अनुच्छिष्टं वा भवति। किन्तु वसुन्धरा वस्तुगत्या सर्वत्र शुद्धा। एवं प्रवर्धने तदुल्लङ्घनेन किं दुष्यति न किञ्चिदपि अर्थः। अभिशिवे लङ्घनं कुर्यात् शिवस्य पादयोः अपि व्याप्ताः येन उल्लङ्घनं क्रियते। शिवे पुरा गर्हिता गर्हितत्वं कुत्सिता कुत्सितत्वम् इत्यस्य विवेचने ये यथोक्तं तु न विवेचितम् अस्माभिः। गर्हितत्वं ये गर्हितत्वं और अगर्हितत्वं ये अत्र गर्हिणं यथा अस्माभिः वेदान्तिभिः तुच्छम् इति पदं वर्तते, आलोकिताकारः तुच्छम् इति पदे निर्दिश्यते, तथैव संसारदशायां प्रसृतः शिवः गर्हितः कुत्सितः तद्विपरीतं स्वमहिम्नि अवस्थितः स्वमहिम्नि अवस्थितः शिवः किं भवति अगर्हितः अकुत्सितः। येषां पारिभाषिकम् एतत् शैवालं। एवं प्रवर्धने तस्य न निमित्तसमुद्गमः। यदि स्वरूप विभ्रंशात् शाक्तरूपादिकल्पना तद्वक्तव्यं निमित्तत्वं किमर्थं रूपमुज्झति यावता सर्वरूपाणि तत्स्वरूप तत् स्वरूप स्वरूपिता जनन परिणामी रूपतां बिना एवं अवस्थान मात्र लक्षण जगत स्थिति प्रवर्तने तस्य न निमित्तं चोद्यम पूर्व कार्याभावात् न इमे ईश्वरस्य ये परमेश्वरस्य निमित्त कारणम् अपि इच्छन्ति। तो अपूर्व कार्याभावात् तस्य निमित्तम् उपादानम् अग्रे उपादानम् इति समवाय कारणवादः अग्रे वक्ष्यति। तत्त्वत्यागे स्यात् तत् कस्यचिद् अर्थस्य अत्र निमित्तं वक्तव्यं पृष्टव्यं किमर्थम् अयं रूपमुज्झति इति। शिवः आत्मनः शिवत्वं किमर्थं परित्यज्य पृथिव्यादिकारेण आकारं बिभर्ति। शक्तित्रय स्वरूपत्वं सर्वं यत्र अस्ति अवस्थितं निमित्तं कल्प्यते तत्र निमित्तं तत्र कल्प्यताम्। अतथात्वे तथा भावो यत्र स्यादथ चोद्यते पत्युरसामञ्जस्यात्। अस्मिन् सूत्रे पाशुपते कश्चित् भेदः वर्तते। स्वयं शिवस्य अभिन्न निमित्तोपादान कारणत्वं यद्वा शक्तेः प्रकृतेर्वा अभिन्न निमित्तोपादान कारणत्वं शिव संपृक्तायाः प्रकृतेर्वा भिन्न निमित्तोपादान कारणत्वम् इति तत्र मीमांसितम्। तदनुरूपं वा वादिना सांख्य परिणामवादिना सत्कार्यवादिना अत्र स्वमतं प्रस्तूयते। अतथात्वे तथा भावो यत्र स्यादथ चोद्यते पुरा शान्तस्वरूपत्वं पश्चात् तादृगमस्ति। यदि अतथात्वे तथा भावः निमित्तं कल्प्यते तत्र निमित्तं तत्र कल्प्यताम्। किञ्चित् वृत्तिः अवलोक्यते। पुरा शान्तस्वरूपत्वं शान्ते शिवत्वं स्थूलेऽपि शिवत्वं तत्र वर्णितं तत्र का शान्तता ब्रूहि शक्तेः किं वस्तुता न ते वस्तुता चेत् तथा भूत शक्तित्रय संगमः। अस्य वृत्तिम् अवलोकनीयम्। इच्छादिशक्तित्रयं त्रयमय चिदात्मकत्वं सर्वस्याम् अवस्थितौ यस्या अवस्थितम् अस्ति तत्र निमित्तं कल्पयेत काक्वा युज्यते किं कल्प्येत नेव कल्पनीयम् इत्यर्थः। यत्र इच्छादिशक्तिमयं चिदात्मकत्वं सर्वस्य यस्य अवस्थितिः सर्वात्मतया यत्र अवस्थितिः तत्र निमित्त कारणं किमर्थं कल्पयेत अर्थात न कल्पयेत। यत्र हि कल्प्यतां निमित्तं तत्र अतद्रूपत्वे तद्रूपत्वोद भवः। यदि निमित्तोपादान कारणत्वम् एक तो तस्य पूर्वं किमपि नास्ति निमित्त उपादानमेव नास्ति उपादानमेव नास्ति अतएव निमित्त कारणत्वे सति तस्य अपूर्वं शिवस्य किं यदा घटनिर्माणाय मृत्तिका इत्यादिकम् उपादानं भवति तत् सृष्टिनिर्माणाय किमपि पूर्ववर्ती नास्य सृष्टेः पूर्वतरम्। अतएव
तद्रूपतोद्भव अथैवं चोद्यते पूर्वं शान्तरूपत्वम् अजगद्रूपत्वं पश्चात् जगद्रूपता इति अपूर्वताया निमित्तं वाच्यम्। अपूर्वताया निमित्तं किं भविष्यति तन्न तत्राभ्युपगम्यते तन्न तस्य निमित्त अपूर्वतायास्य पूर्वं यद् भवति तस्यापि कश्चित् निमित्तं भवितव्यम्। एवं न भवति यत्र अभ्युपगमे शान्तेऽपि शिवत्वं स्थूलेऽपि जगद्रूपत्वेऽपि शिवत्वमेव वर्णितं तत्र शिवरूपता का स्यात् ब्रूयेत इत्यादिनाः आक्षिप्यते। शान्तरूपी तव वस्तुः वस्तु च सत्तामयं सत्ता भवत्ता भवनकर्तृता स्वातन्त्र्यात्मकं च कर्तृत्वं चिद्रूपस्य इच्छादिशक्तिमत इति सर्वं वस्तुः शिवः। अनेन वादिनः दत्तोत्तरम्। अंगाररूपे किं वहन्नो वर्णिता न क्रिया ज्वालादिके यथ सावस्था न क्रिया ज्ञान रूपिणी। अंगार यदि अत्र वह्निः और अंगार इत्यनयोः दृष्टान्ते वह्नि इत्यादिना ज्वालादिके यथ सावस्था न क्रिया ज्ञान रूपिणी निगच्छा न च शक्येत वक्तुमेव कदाचन अस्ति स्थितौ असौ एतस्याम् अवस्थायां शिवो यदि नैषा क्रिया भवति किं निरच्छेः किं क्रिया भवेत् निर्ज्ञाने ये इच्छा इत्यादिकम् इच्छादि संयोगात् पूर्वं ये यद् अस्माभिः यद् उच्यते वेदान्तेषु इच्छा मात्रं प्रभोः सृष्टिः आप्तकामस्य का स्पृहा आप्तकामस्य दैवस्येषु स्वभावोऽयम् आप्तकामस्य का स्पृहा। अत्र इच्छाशक्तेः एव निरिच्छेः किं क्रिया भवेत् आदौ ज्ञानजन्या भवेत् इच्छा इच्छाजन्या क्रिया भवेत् इति तारतम्यम्। नैषा क्रिया भवति किं निरिच्छे किं क्रिया भवेत् निर्ज्ञाने वा ततो ज्ञेयम् स्थितिः। अतएव शक्तिं विना ज्ञानेच्छा क्रिया इति शक्तित्रयं विना स्थितिः भवति किमपि न सिद्ध्यति। स्पष्टमेव अग्रे अथ चित्रत्वमत्रास्ति भावपुञ्जेन तत्शिवे शिवस्य तत्स्वरूपत्वं परस्परम्। ये वैचित्र्य चित्रीकृतं यत् अस्माभिः दक्षिणामूर्ति स्तोत्रे पठ्यते चित्रत्वं भावपुञ्जे वर्तते शिवे चित्रत्वं नास्ति। शिवस्य तत्स्वरूपत्वं वैचित्र्यं यत् परस्परम्। ये परस्परं वैचित्र्यं तर्हि एव भवति। प्रथमे मङ्गलश्लोके वृत्तिकारेण एवं युक्तं सर्वभावोद्भव सर्वाद्भुतभवोद्भवे। अतीव अद्भुतम् एतत्। कथम् अद्भुतं यत् शिवे वैचित्र्यं नास्ति शिवस्य यत् जगदाकारेण जगदाकारं बिभ्रतः शिवस्य वैचित्र्यं एकस्मिन्नेव शिवे वैचित्र्याभावः तस्यैव जगदाद्याकारेण स्थितस्य वैचित्र्यमपि वर्तते इत्येव महद्वैचित्र्यम्। अपेक्ष भाववैचित्र्यं तस्य तेभ्यो विचित्रता शिवात्मकं यद्वत् कथनीयम् इहाग्रता। अग्रे अग्रतः इत्यस्य अर्थः किं निश्चयेन अग्रे भविष्यति इति खलु न यत् भिन्ने अर्थे अग्रतः इति भवति किञ्चित् वृत्तिः प्रदर्श्यते। अग्रतः वक्ष्यते इति तथाग्रे वक्ष्यते चित् स्वरूपत्वेन शिवात्मकं यत् न्यायानुसारेण तथाग्रते वक्ष्यते। यदो अत्र तर्केण अपि स्थापयितुं शक्यते। अतएव न्यायानुसारेण इतः परम अग्रे वक्ष्यते। जलाहरणशक्तस्य घटो यदि न भण्यते घट केवल एवात्र तदेवं विधमुच्यताम्। घटस्य क्रियाशक्ति संयोगः कथं भवति इति दृष्टान्ते उच्यते। यदि घटस्य जलाहरणशक्तिः घटे नास्ति घटः केवल एवात्र तदेवं विधमुच्यताम्। तो घटस्य केवलं घटमात्रं घटस्य यदि जल आहरणादि क्रिया घटेन न क्रियते तो लक्षणं घटेन नानावादेर् नो विरोधः। यदि चात्र जगद्युदाहरण शक्तो घटो नोच्यते अपितु केवलस्तत्क्रिया वेशशून्य एव घटः तदेतत् सदृशम् एव केवल शिवो न जगद्रूपः इत्येतत् उच्यताम्। यतो हि ईश्वरस्य शिवस्य जगत्कर्तृत्वादिकं भवति एव अतएव शिवः न जगद्रूपः इत्येतत् उच्यतां। तन्मयेष्टम् अस्माभिः जलाहरणादिभिः एव घटस्य घटत्वं भवति। अतएव क्रियादिसंयोगेन
जगद्रूप शिव एव जगद्रूपः इत्येव वक्तव्यं। नानावादैर्नो विरोधः कथनीयं यः ग्रतः उक्तं च कालपादादौ आगोपालाङ्गनादि गोपालाङ्गनादिवत् गोपालाङ्गनादि रुद्र्यामपि वर्तते। उतैनं गोपादृशन्नदृशन्नुदाहार्यः सदृष्टो मृळयातिनः। कालपाद आगमे कालपाद कालोत्तरतन्त्रे कालोत्तरतन्त्रे शिवस्य गोपाल अङ्गनादिषु शिवस्य अत्र अर्थान्तर ऊहे यस्य पारमार्थिके रहस्ये ये अहमहमिति स्फुरणा भवति। अहमहं स्फुरणा यत् सर्वप्राणिषु सामान्यं भवति। कोऽपि सर्वो जनः अहमस्मि इत्येव जानाति, अहं नास्मि इति न कस्यापि प्रत्ययः भवति। अत एव तत्र आगोपाल अङ्गनादिषु अहम् अहम् इति स्फुरणायाः सामान्यतया इत्येव तत्र तदैक्यं खेडपालोऽपि प्राह या काचन स्थिता शक्तिः पदार्थजातस्य देवदेवस्य सा किल शक्तिमता मुक्ता सर्वत्रैव एव अनेन ये एको रुद्र इत्यादि श्रुतौ अपि उक्तं। श्रुतिः वर्तते एको रुद्र न द्वितीयाय तस्थुः। अस्मिन् श्रुतिवाक्येपि ये शैवाः ये घनघोरागमिकाः भवन्ति ते तैः श्रुतिप्रमाणं नाद्रियते, नैव उदाह्रियते। कथम् उदाहरितम् अनेन? एको रुद्र इत्यादि श्रुतौ उक्तं तथा परः पुरुषः एव इदम् इति इतिहासादिषु उदितम्। महेशस्य पूर्तित्वं यावत् पार्थिवमूढता सारोधीदिति चे वेदेऽस्ति नार्थवादो निरर्थकः। इत्येव रुद्रस्य रुद्रत्वम् अभूत् इति कश्चित् ब्राह्मणग्रन्थे एवं वर्तते। अर्थवादः निरर्थकः नास्ति। अत्र भङ्ग्या एवं सूच्यते, मूले सोमानन्दपादस्य मतं वृत्तिकारस्य भटोत्पलस्य मतात् अपि किञ्चित् अपेक्षाकृतम् अधिकमिव आदरणीयं भवति। यतोहि अनेन वेदप्रमाणम् एकान्ततः न शक्यते। भटोत्कलात् अग्रे अभिनवगुप्तादयः तत्र प्रमाणपराकस्य उपयोगिता आवश्यकता वा इति ब्रुवाणाः वेदप्रमाणं न स्वीकुर्वन्ति। बौद्धाः तेभ्यः ये अद्वैतवादिनः बौद्ध शून्यवादी मत अविदुराः इति उक्तं, किन्तु तद्दूषणं येषु एव आपद्यते। शून्यवादिमतात् दूरं वा इति प्रसङ्गः नास्ति, किन्तु प्रमाणानादरात् इमे अर्थात् सोमानन्दस्य उत्तरवर्तिनः स्वतः बौद्धकौटौ प्रविष्टाः, नास्तिककौटौ प्रविष्टाः, किन्तु एभ्यः तत् न क्रियते। अनेन सोमानन्दपादेन वरं वाक्यम् उदाहरणं ये महेशस्य अष्टमूर्तित्वम् अस्य ब्रह्मसूत्रस्य श्रीकण्ठी व्याख्यायां वर्तते। श्रीकण्ठव्याख्या हिमांशुः तदग्रे भविष्यति। विधियङ्गत्वेन चेत् सत्ता नासत्यस्यङ्गता स्थिता अर्थवादाद् अपि फलं रात्रिकृतुर्दर्शिता। विध्यङ्गेन सोरोदित ये आगोपालाङ्गना बाला नित्यमेव ब्रुवन्ति तं। कथं ब्रुवन्ति? शिवम् अहमपिति स्फुरणाय। अहमिति स्फुरणा सर्वत्र प्राणजातेषु भवति। स एव शिवः अहम् इति महामन्त्र। येषां मते महामन्त्रः अकार हकार मकार एव महामन्त्रः मन्यते। महामन्त्रवीर्यानुभवः इति प्रतिविज्ञाहृदये सूत्रेषु वर्तते। तत्र महामन्त्रम् अकार हकार मकारः एव मन्यते। स च अहम् इति स्फुरणा सर्वप्राणजातेषु भवति। यतोहि अहं नास्मि इति न कस्यापि प्रत्ययः, सर्वो जनः अहमस्मि इत्येव प्रत्येति। तो तस्य अस्य अर्थः उतैनङ्गोपादृशन्नुदाहार्यः इत्यस्य केचन पारमार्थिको अर्थः एवं विधम् अपि कुर्वन्ति। यतश्च देवदेव शक्तिरेव पदार्थशक्तिरुक्ता शक्तिशक्ता मतावश्च न भेदस्ततो देवदेव एव पदार्थ इत्युक्तं भवति।
देवदेवस्य इति देवदेव एव पदार्थः भवति। देवः यदि द्युः किं प्रकाश द्योतनार्थम् अपि प्रकाश धातुः एवं भवति, द्योतनार्थं। देवदेव इति स्वप्रकाशः इति यदिदम् इदं स एको रुद्रः इति च रुद्रैक्यम्। न द्वितीयो कश्चन, मूलश्रुति एको रुद्रो वतस्ते न वै द्वितीयो कश्चन, ये मन्ये मे काठकाः भविष्यन्ति कठशाखायाम् एवं यदा कश्चित् मन्त्रः श्वेताश्वतारेषु एको रुद्रः न द्वितीयाय तस्थो एवं मन्त्रः वर्तते मूलः। परपुरुष एवेदं सर्वम् इति चोक्तं वेदे पुराणे इतिहासादिषु चाष्टमूर्तित्वम् उक्तं महेश्वरस्य। तत्र अत्यन्त तामसपार्थिवतत्त्वरूपेण मूलतापि स्वरूपमेव, मूलतः तामसरूपेण अपि परिणतः शिवः पार्थिवतत्त्वरूपेण मूलतापि शिवस्य स्वरूप एव। तर्ह्येव सर्वो जनाः पार्थिवेश्वरं समर्च्यते, पार्थिवेश्वरम् अभिषिच्यते, फलं च प्राप्नोति। ये पंचदश्यां वर्तते वसी कुद्दालादीनामपि किं करणे येषां मार्जनेन जनाः अभीष्टं फलं प्राप्नुवन्ति। पंचदश्याम् उक्तं न वा? न स्मर्यते। न स्मर्य पसी बसी कुद्दालादीनां टङ्कवस्यादीनां समर्जनेन ये केचन कृषिबलादयः येषां वर्षणां कुर्वन्ति। तत्र कर्षणं पुष्कलं किं पुष्कलं फलादीनां शस्यम् इत्यादि फलं प्राप्यते। तो यदि येषां विश्वस्य अवयवस्य अर्जने ईदृशं फलं प्राप्यते, सम्पूर्णस्य विश्वजातस्य परमेश्वरस्य आराधनस्य कियत् फलं भविष्यति। किन्तु अत्र पार्थिवतत्त्वरूपेण मूढतापि शिवस्य स्वरूपम् एव, तस्य रूपस्य समर्जनेन अपि शिवः प्रसीदति एव आपाततः। एवम् अस्य अर्थः करणीयः। सोरोदित इति रुद्रशक्ति निर्वचनेऽपि वेदोक्तं किञ्चित् वृत्ति पठति। अर्थवादोऽयम् असत्यार्थो विध्यनुष्ठानतात्पर्यात् इत्येतदपि न युक्तम्। यदि तत्केवलं जनानां रोचनार्थम् एवं प्रोक्तं सोरोदित इत्यादिभिः, तो तत्सर्वम् अर्थवादमात्रम् इति न वक्तव्यं। तत्र वस्तुतः पारमार्थिकं रहस्यमेतत्। अर्थवादस्य या विध्यङ्गता सत्या सा कथं सत्यस्य अर्थस्य स्यात्, कथम् असत्यस्य अर्थस्य विध्यङ्गता अर्थवादस्य न भवितुमर्हति। स्वार्थम् अविदधान एव हि अर्थवादो भवति, न सु वेदेऽपि मिथ्यार्थः। अनेन किञ्चित् ब्राह्मणमूलत्वं सूचितम् आत्मनः भट्टोत्पलेन। ब्राह्मणेभ्यः अर्थवादः न करणीयम् इति स्मृतिषु उक्तम्। अर्थवादस्तु क्रियते एव खलु। भूतार्थवादः ब्राह्मणानां कृते निषिद्धं भवति। ब्राह्मणेन यस्य यथोक्तं फलं यो ह वै विश्वस्य मित्रत्वं वेद विश्वं ह वै यस्य मित्रं भवति इति अर्थवादः विश्वामित्रस्य ये केवलं प्ररोचनार्थं भवति, तद् ब्राह्मणेन न आशङ्कितव्यम्। एवं स्मृतिषु वाक्यं वर्तते। तो रात्रिकृतषु अर्थवादप्रमाण्ये नैव अनुष्ठेयत्वात् फलं प्रदर्शितं जैमिनीयैः, तदत्र नास्ति। बन्धमोक्षं न भिद्येते सर्वत्रैव शिवत्वतः। पुरा का परिणामवादी मते यत् व्यवहारोच्छेदः आशंकितं, यद् बन्धमोक्षः न स्यात् और शास्त्रगुरु वैयर्थ्यं स्यात्, तत्सर्वम् अत्र एकस्मिन् एव श्लोके समाधत्तं। बन्धमोक्षो न विद्येते। कथं न विद्येते? यतः शिवत्वतः सर्वत्रैव शिवत्वात् शिवस्य सर्वव्यापकत्व व्याप्यव्यापकत्वमपि न मन्यते। सर्वं शिव एव सर्वम् इति, शिव एव जगाद्याकारेण स्फुरति इति कृत्वा बन्धमोक्षौ न भिद्येत। बन्धेऽपि मोक्षेऽपि बाधा न आयाति। यावदेतं जानाति, यावत् आत्मनः गुरुणा शक्तपादादिभिः अनुग्रहेण कञ्चुक पंचक अपनोदनं न क्रियते, यावत् पाशबद्धो भवेत् जन्तुः पाशमुक्तः सदाशिव, पाशबद्धो भवेत् जीवः पाशमुक्तः सदाशिव। यावत् सदाशिवेन नानुग्रहीतः पाशमुक्तः न भवति, तावदेव तस्य बन्धः। एवं शक्तिपातलाभे सति गुरुणा अनुगृहीते सति तस्य मोक्षः भवति। तो एवं बन्धमोक्ष प्रसंगः
वैयर्थं न गच्छति, बन्धः अपि भवति, मोक्षः अपि भवति। विज्ञानमीदृक् सर्वस्य कस्मात् न स्याद् विमोहिता, सर्वेषा सैव एषा च संसारो बन्धमोक्षौ अतः स्मृतः। ईदृग् विज्ञानम् ईदृक् सर्वस्य कस्मात् न स्याद् विमोहिता, ये विज्ञानम् ईदृक् सर्व यदि सर्वस्य शिवत्वे बन्धमोक्षाभावः शिवोऽहम् इति सर्वस्यैव किमिति ज्ञानं न भवति, तो तत्र विमोहिता भवति एव संसारे। सर्वो जनाः किं विदङ्कारास्पदेभ्यः पृथक् स्वात्मानं सर्वो लोकः जानाति, दुःखं च प्रतीयते। परमार्थतः जानाति, स आत्मनः मात्रत्वं जानाति, किन्तु करणादि तादात्म्यापन्नः स प्रसरदशायाम् आत्मानं विस्मारयति, मोहिता जायते। अतएव शास्त्रारम्भः अपि न व्यर्थः। तद्व्यामोहनिवारणाय इति अस्य ईश्वरप्रतिविज्ञायां प्रथम एव प्रसंगे अनेन उक्तम् आचार्येण। कस्मात् न स्याद् विमोहिता इत्यस्य का भावः? कस्मात् न स्याद् विमोहिता नाम भवति सर्वस्य विज्ञानं भवति, विज्ञानम् ईदृक् सर्वस्य चेत् तर्हि कस्मात् न स्याद् विमोहिता इति, तर्हि विमोहिता न स्यादेव। विमोहिता यतो हि विमोहिताः भवन्ति अस्मात् अस्य विस्मारणात्, अस्य अविज्ञानात्, आत्मनः शिवत्व ज्ञानाभावे, शिवत्व ज्ञानाभावः भवति एव सर्वेषां, तेन व्यामोहिता विमोहिता भवति। तद्व्यावर्तनाय ये शास्त्र गुरूपसदनं य ईश्वर भक्ति इत्यादिकं क्रियते। सैवेषा च संसारो बन्धमोक्षौ अतः स्थितौ। बन्धः अपि भवति, मोक्षः अपि भवति। यदि आत्मनः शिवसद्भावे सति मोक्षः भवति, यावदेतन् न जानाति तावत् व्यामोहः भवति। मोह एव बन्धः। अतएव अनेन बन्धमोक्ष वैयर्थं निवारितम्। शिवात् सर्वत्र सर्वस्य शिवात्मभावे बन्धमोक्षः, बन्धमोक्षकल्पना सर्वत्र शिवात्मभावे बन्धः अपि सिद्ध्यति, मोक्षः अपि सिद्ध्यति, और पुरुषार्थ सर्वं गुरुशास्त्रादि व्यवस्था अपि सिद्ध्यति, और व्यवहार उच्छेदः अपि न भवति। परिणामत्वे सर्वविधः अनर्थः समायाति। विभिन्न शिवपक्षे तु सत्ये दारुण्यं परतृणो प्रतीतिमात्रमेवात्र तावता बन्धमोक्षता। शिवस्य अस्य पूर्वम् इति एके ईश्वर प्रतिविज्ञायाम् येषां शिवाद्वैत ईश्वराद्वैत पूर्ववर्तिनः केचन संप्रदायाः आसन्, तेषां रौद्र इति नामधेयः। रौद्र संप्रदायाः आसन्। ते शिवस्य शिवः जीवशिवः परशिवात् भिन्नम् इति प्रतिपादयन्ति स्म। तेषां मतं अत्र निदिते। विभिन्न शिवपक्षे तु सत्ये दार्ढ्यं परतृणो प्रतीति मात्रमेवात्र तावता बन्धमोक्षता। यदा तो सर्व एव भावाः कर्तृत्वादि इच्छाशक्ति योगात् प्रत्येकं शिवरूपा इति पक्षः, तदा तत्र विभिन्न शिवपक्षे सत्ये केचन एक एव शिवः न मनन्ति। शिवः नाना रूपं शिवः इति प्रतिपादयन्ति। विभिन्न शिवपक्षे सत्ये तथा स्थितस्य अर्थभेदस्य दानं। यदा तु एकशिवत्वमेव तत्त्वं तदा तस्मिन् पक्षे न दार्ढ्यं भेदस्य, अपि तु शिवाभेदप्रतीतिमात्रं मोक्षः। शिवस्य भेदप्रतीतिमात्रम् एव मोक्षः, तदप्रतीतिस्तु बन्धः। यदि शिवे नानात्वं कल्प्यते तदेव बन्धः। शिवे नानात्वे कल्पिते सति बन्धः समायाति। शिवस्य एकत्वे एकत्वबोधे सति बन्धः व्येति, अर्थात् मोक्षः भवति। न तु वस्त्वन्यथात्वे बन्धमोक्षयोर्बन्धमोक्षता। वस्त्वन्यथात्वे नाम यथा बन्धः भवति निगडादिभिर्बन्धः, तस्यैव बन्धः इति नाम। यदि मोक्षः भवति तस्य मोक्षः भवति, अर्थात् बन्धमोक्षव्यवस्था अत्र वास्तविकं मन्यते। यथास्मदादिभिः मन्यते अनात्मभूते देहादौ आत्मबुद्धिस्देहिनां साविद्यात् कृतो बन्धस्तन्नाशो मोक्ष उच्यते। तद्वत् अत्र न उवनीयम्। नासत्ये सत्यबुद्धित्व खण्डनात्रास्ति काचन कथनं सर्वसाम्यं विवादि हननाय च। असत्ये सत्यबुद्धित्व खण्डन अत्र
नास्ति असत्ये भ्रान्तिरूपा खण्डनास्ति न चाप्यत्र भेदेषु असत्येषु सत्त्वबुद्ध्या भ्रान्तिरूपा खण्डना अस्ति वेदोक्तवत् यतो भावानां सर्वेषामेव शिवत्वरूपे सति बहुत्वम् एकत्वं वा नासत्ये बुद्धित्व खण्डना अत्र नास्ति। अत्र वेदान्ति मतं विवर्तवादी मतं अत्र अध्यास मतः अत्र अतस्मिन् सद्बुद्धिः अत्र न खण्ड्यते। कथनं सर्वसाम्याय विवादि हननाय च यत् पुनः शिवत्वेन अनैक्यस्य कथनं तत् सर्वेषां शिवतत्वेन साम्य उत्कर्ष अपकर्ष निवारणाय यदि वा ये शिवत्वं भावानां न प्रतिजानीते तद्वादि पराजयाय एवं ऊह। अत्र ये असत्य सत्यत्व बुद्धि यावत्तु सामान्यं तदस्माभिः खण्डितम् इति अनेन प्रोक्तम्। राजू शर्मा महाभागा तथा तथा शिवावस्था स्वेच्छातः स तदात्मकः तदात्मत्वे नास्ति बन्धस्तदभावात् न मोक्षणम्। भेदेपि तथा भेदरूपेण शिवस्य अवस्थानं स्वेच्छावशात् स च भेदः शिवात्मकः। अत्र भेदः अपि शिवात्मकः इति प्रतिपादितम्। एवं च भेदस्य शिवात्मकत्वे नास्ति बन्धस्तदभावात् तदपेक्षो न मोक्षोऽस्ति। ये अस्माकं यत् मतं वर्तते बन्धमोक्षौ न विद्येते नित्यमुक्तस्य चात्मनः तदेव अत्र अनुवादः। किमर्थं गुरुशास्त्रादि अस्य वादिनः अस्माकं मतम् उपस्थाप्य तस्य खण्डनं किमर्थं गुरुशास्त्रादि चेत् तथा तदवस्थितेः देवस्य शास्त्रात् बोधेन किं प्रयोजनमेव च किमर्थं भवता आरब्धं शास्त्रबोधाय कस्य वा वादिपृच्छति यदि नित्यमुक्तस्य तदपेक्षया मोक्षः अपि नास्ति बन्धः अपि नास्ति सर्वात्मा शिवः सर्वभूतात्मा सर्वात्मा शिवः सर्वात्मा सन् न तु बन्धः न तु मोक्षः शिवे बन्धमोक्षकल्पना नास्ति शिवश्च सर्वात्मा। तो अतएव गुरुशास्त्रादीनां स्थितिः कथं स्यात् और शास्त्रात् बोधेन किं प्रयोजनं भवतां किमर्थं भवता शास्त्रं कस्य बोधस्य वा शास्त्रारम्भः एव वै व्यर्थं भविष्यति और कस्य बोधनाय शास्त्रार्थः। अत्र किञ्चित् वेदान्ति मतेन साम्यता वर्तते। भगवन् दक्षिणेषु एकः सम्प्रदायः वर्तते तेषां कैवल्याद्वैतवादिनः। श्रुतम् एव भवता कैवल्याद्वैतं दक्षिणभारते एकः सम्प्रदायः आसीत् इदानीं न जाने तेषां केचन अनुयायिनः सन्ति न वा किन्तु कैवल्याद्वैतवादी मते येषां कश्चित् विशिष्टाद्वैतखण्डनाय खण्डनपरः कश्चित् ग्रन्थः वर्तते। तत्र येषाम् एवमेव प्रतिपादितं कैवल्याद्वैतवादिनः केवलं मकारमात्रम् अत्र ईश्वरे अहं किं नाम तस्य अङ्ग्रोपासनाया ईश्वरे अङ्ग्रोपासनां कुर्वन्ति अङ्ग्रोपासनां कुर्वन्ति। तो येषां मते शैवाद्वैत ईश्वराद्वैत मतेन सुष्ठु संगतं वर्तते। जस्य अग्रे अनेन किं समाधानं क्रियते इति समापयामि। स एवेत्थं स्वेच्छयास्ते तत्कर्तृत्वेन बोध्यतः स एव बुद्धरूपत्वे तथा भवति लक्षणं स एव सम्प्रजायेत तदनुष्ठानतत्परः फलं वा तदनुष्ठाने स एव हि तदा भवेत्। अत्र ये ईश्वराद्वैतम् अस्मिन् एव सम्पूर्णम् ईश्वराद्वैतिकम् इन नट्शेल् इति नामधेयः। स एव इत्थं स्वेच्छया आस्ते तत्कर्तृत्वेन बोध्यतः तस्यैव स्वेच्छया एवम् आस्ते स एव बुद्धिरूपत्वे स्वयं बद्धः भवति स्वयं च मुक्तः भवति स्वयं च बोधाय यत्नं करोति स्वयं च मोक्षाय अनुष्ठानं करोति फलं वा तद् अनुष्ठाने स एव हि तदा भवेत्। तस्य अनुष्ठानस्य फलमपि स स्वयमेव भवति तस्य विजातीयाः काचित् सत्ता नास्ति। शास्त्र सम्पदे तथा अर्थकामादिफलरूपत्वेनापि स एव स्वकाले भवति। वादित्व प्रतिवादित्वे कस्मात् व्यवहाराय वा सर्वं व्यवहारो न वस्तुतः व्यवहारस्तु व्यवहाराय एव भवति। व्यवहारस्तु न वस्तुतः तस्माकं मते अव्यवहार्यम्
ये वर्तते अलक्षणमचिन्त्यमप्युपदेशम् अव्यवहार्यम् अव्यवहार्यं पदम् अत्र यथावत् तेन आहृतं सोमानन्दपादेन। वादित्व प्रतिवादित्वे कस्माच्चेन तस्यते व्यवहाराय वा सर्वं व्यवहारो न वस्तुगा व्यवहारः वस्तुगा न भवति व्यवहाराय एव व्यवहारं भवति स्वरूपगं वस्तुगं विद्धि व्यवहारो न जातु चेत् तदैश्वर व्यवस्थानात् अवस्थाभास रूपतः। अवस्थाभास रूप तदैश्वर व्यवस्थानात् अवस्थाभास रूपतः वस्तुगं स्वरूपं भवति व्यवहारः वस्तुगं न भवति। आत्मनः अव्यवहार्य शिवस्य अव्यवहार्यत्वम् अपि अनेन अत्र स्थापितम्। अतः एव ईश्वर प्रतिविज्ञोक्तनीत्या तदवस्त्वपि अवस्त्वपि प्रकाशमानं चिद्रूपम् एव तद् अवस्त्वपि चिद्रूपम् एव। शैवेषु अवस्था यद् अवस्थं कः सद्भावविशेषः गगनकुसुमात् भवति कुसुमस्य अवस्थभूतस्य अपि सद्भावं मन्यते। यतोहि अस्य सिद्धिः अपि चिदात्मकत्वे सति एव गगनकुसुमस्य सिद्धिर्भवति। तत्र गगन कुसुमः अवस्थभूतः इत्यादि पदानाम् असद्भावः एकान्ततः असद्भावः न मन्यते कैश्चित्। तद् भवति वन्ध्यापुत्रः न तत्त्वेन मायया वापि जायते। तेषां मते वन्ध्यापुत्रं भवति एव। किं वन्ध्यापुत्र पदार्थः भवति न वा? पदार्थः इति न भवति। किं तत् वस्तुशून्य विकल्पः इति उच्यते खलु। शब्दज्ञानानुपाति वस्तुशून्यः विकल्पः ता च वृत्त्या वस्तुविकल्पः अपि वृत्त्याकारः भवति न वा? वृत्त्याकारः भवति। अस्माकं मते न भवति, येषां मते अपि न भवति। किन्तु ये ईश्वर प्रतिविज्ञा रीत्या ये स्वप्नादीनां स्पष्टावभासनात् येषां सत्ता मन्यते। स्वप्न मनोरथादीनामपि येषां भासकत्वं यावत्तु सामान्यं भवति। तो एवं वन्ध्यापुत्रा कः सद्भावविषयकः गगनपुष्पात् भवति गगनपुष्पस्य अपि सद्भावः मन्यते। चिद्रूपत्वं भासमानत्वं मन्यते। मिथ्यात्वेन भासमानत्वमपि भासमानत्वं यावत्तु सामान्यं न वा? अस्ति एवं केवलं बाह्ये प्रकाशनाभावाद् वस्तु उच्यते। तदाह सर्वमेकेन रूपेण यद्विचार्यं तथाग्रतः तथा तत्शिव संस्थिते तत्फलाफलयोगेन युक्तता तस्य संस्थितेः तयोः सर्वं च वस्तु अवस्तु इत्यनयोः अत्र मीमांसा क्रियते। तयोः फलेन न्यूनतया वा विपरीतेन फलेन अफलेन योगः अथवा फलेन अयोगो अथवापि अधर्मस्य अफलेन अनिष्टेन फलेन योगः तेन हेतुना युक्ता युक्तता न्याय्या शिवस्य तथा स्थितिर्हेतुः सर्वथा यद्यत् प्रतिभासते चित् तत् चिद्रूप शिवात्मकम् एव। यद्यत् प्रतिभासते तत्सर्वं शिवात्मकम्। अभी स्वप्न मनोरज स्पष्ट अपि तत्र स्पष्टावभासनात् इति एका कारिका ईश्वर प्रतिविज्ञायां वर्तते। निमित्त समवायवादी वैचित्र्यं तद् विचित्रता कारणस्यैक रूपत्वे दोषस्थितयात्मता राजाज्ञा समादिष्टा स्वयं वास निमित्तकम्। ये राजाज्ञा समादिष्टा राजाज्ञा समा ये निमित्त सम कारण से न दोष न राजाज्ञा समादिष्टा स्वयं वा सनिमित्तकम्। ये राजाज्ञया समा यथा राजा आज्ञापयतिकं कस्मैचित् शिवस्य एकस्यैव कारणत्वे निमित्तसमवायी समवायित्व वैचित्र्येण तस्य विचित्रता त्रितयात्मताख्या न दोषः उक्तन्यायेन यतो राजाज्ञा न समातुल्योपदिष्टा अपितु राजाज्ञा रूप साम्ये अपि अन्यथा भेदः। यथा राजाज्ञा भवति राजाज्ञा सदृशं मन्यत् किमपि न भवति। तो तद्वत् राजाज्ञा रूप साम्येपि अन्यथा भेदः राजाज्ञा और राजाज्ञा समान तत्तुल्य आज्ञा अनयोर्भेदः वर्तते। तद्वत् तन्तुरूपेण संयोगरूपेण च सन्निमित्तम् अपि आस्ते अथवा स्वयं स तावत् निमित्तकारणं तदिच्छा समवायी कारणं घटादिवस्तुनः सत्तिच्छान्वयात् स च अवयवसंयोगः सहकारी समवायी कारणमित्यर्थः। स्पष्टम्?
मतलब तु इत्युक्ते कथञ्चिदपि योजयितुं शक्यते इत्येव अर्थः इत्यर्थः। भेदवशात्। अथवा तस्य एकत्वेपि त्रित्वं त्रित्वं यथोक्तप्रकारं व्यपदेशात् व्यवहारात् सर्वभेदव्यवहारस्य अभेदाख्यातिरूपत्वं एवञ्च तस्यैवातिरो समवायि असमवायि निमित्तं सर्वं व्यपदेशात् योजयितुं शक्यते इत्यागतम्। इत्यर्थः। न पृथिव्यादिके तस्मिन् कल्पना संप्रवर्तते तथात्वे नैव कृप्तत्वाद् तदेतत् कल्पना भवेत्। न पृथिव्यादिके तस्मिन् कल्पना प्रवर्तते तथात्वे नैव कृप्तत्वाद् एतत् कल्पना भवेत्। तदेव कल्पितं किं सत्ये किं नामास्तु सत्ये कल्पना। कल्पना। ये वादी वर्तते, ये आक्षेपः यद्वा सिद्धान्ती पूर्वपक्षः एतत् किञ्चित् उपरि अच्छा क्रियते। पृथिव्यादिके उपरि उपरि क्रियते। न च पृथिव्यादिरूपे पृथिव्यादिरूपया च ये स्वयं वादिना मतम् आशङ्क्य तन् निराकरोति। न च पृथिव्यादिरूपतया प्रतीयमाने भावजाते शिवरूपिता कल्पिता भवति। यथा पृथिव्यादिरूपते प्रतीयमाने भावजाते शिवरूपिता कल्पिता भवति। यथा मृत पार्थिवेश्वर पूजनादौ तत्र मृतपिण्डं निर्माय तस्मिन् शिवबुद्धिः क्रियते, तद्वत् अत्र शिवरूपिता कल्पिता न भवति। वस्तु यैव पृथिव्यादिरूपेण वा शिवतत्त्वस्य कृप्तत्वात् शिवतत्त्वं वस्तु स्थित्या एव पृथिव्यादिरूपेण शिव एव स्वयं साक्षात् व्याप्नोति। यदि शिवरूपिता कल्पिता न भवति तद्रूपं यदा वसीयते यथा मनुराज्यादि तदा तत्कल्पना कल्पमानं भवेत्। यदि तत्र शिवस्य तत्र कल्पितत्वं न मन्यते, कृप्तत्वं मन्यते। शिवः मृदादिषु कल्पितं नास्ति, तत्र मृदादिषु क्लिप्तं वर्तते। न पृथिव्यादि क्लिर्पि इति धातोः का अर्थः रामसलाई महाभागाः सन्ति किम्? सन्ति क्लिप्तं क्लिपि सम्पद्यमाने शोभनं सम्पद्यमाने भवति। तो शिवः तत्र सम्पद्यमाने क्लिप्तं भवति, निष्ठायां क्लिप्तं भविष्यति, सम्पन्नम् एव तावत्। तद् किं कल्पितं भवति? यावता यदि मनोराज्यादिषु यत्किमपि कल्पितं स्यात्, मनोराज्ये किमपि कल्पितं भवति, तो अत्र कल्पितं नास्ति, वस्तुतः शिवः कृप्तम् एव तावत्। यावता साक्षात् शिव एव सर्वम् इति वस्तुस्थित्या पृथिव्यादि शिव एव। शिवत्वेन किं कल्पितं भवति? न भवति इत्यर्थः। शिवत्वेन किमपि न कल्पितं। अन्यथापि अशिवेन यदि कस्मिंश्चित् स्थले शिवत्वं कल्पितं स्यात् तत्तु कल्पना एव। किन्तु अत्र तस्य कल्पनायाः असति शिवः कृप्तं भवति। तत्र अत्र व्याप्तिः अपि न वक्तव्यं। पृथिव्यादि आकारेण शिव एव स्वात्मानं बिभर्ति, शिव एव तत्र वर्तमानः सर्वात्मत्वात्, अतैव कृप्तत्वम्। अथ सति तस्मिन् एव कल्पना इति कथ्यते तदवस्तु। अतस्मिन् तत्कल्पना इति केचन विवर्तवादिनः कथयन्ति। अतस्मिन् तद्बुद्धिः तदवस्तु, अतस्तत्र कल्पना इति नामकृतिः। तत्र कल्पना इति न भवति। कल्पितं सर्पस्य अवस्तुभूतः सर्पः रज्ज्वादौ कल्प्यते। यद् ब्रह्मवशात् प्रतीयते, कल्पितं भवति। तो तद्वत् इह नास्ति। तत्र वस्तुतः शिव एव कृप्तं भवति। स्वास्मिन् कटकेश सुवर्णत्वं कुण्डले कल्पना अस्ति किं? चित्रवन्नाव अशोकादौ कल्पना राजते क्वचित्। श्रुति कृप्ति कल्पनयोर्भेदः येन जानन्ति नौमिताम्। ये कटकेश सुवर्णस्तं कुण्डले कल्पना अस्ति किं? सुवर्णं कटके सुवर्णत्वं वर्तते, तो स एव सुवर्णं कुण्डलाकृतिः। कुण्डलं
तत्र वस्तुतः वर्तते। अत्र कल्पनाया किं कल्पना, कल्पना कुतस्मात् कल्प्यते? चित्रवन्नावशोकादौ कल्पना राजते क्वचित्। ये अशोकवनिकायां यदानीं भगवती सीता अशोक शिंशपावृक्षः आसीत्, अशोकवृक्षः आसीत् भगवान्। एक अत्र वैष्णवः कः वर्तते? मोहित जी। भगवती सीता अशोकवाटिकायाम् अशोकवृक्षस्य मूले स्थिता, शिंशपावृक्षस्य मूले वा स्थिता? किं वैद्य? इदानीं भगवती सीता, ये रावणः छलेन भगवान् श्रीरामः हतः युद्धे, लक्ष्मणस्य पराजिताः पराङ्गताः इति व्यामोहनाय भगवतीं सीतां व्यथयितुम् एवं वदति। तदानीं भगवती अशोकं प्रार्थयति, वृक्षं। तो ततः एकः अशोकपुष्पं भूमौ निपतति। तो सा अतीव प्रहृष्टा यत् मम दाहाय अशोकेन, मम दाहाय अग्निः अत्र आगतः, अनया स्वात्मानं आत्मनः आत्मदाह करिष्यामि इति कश्चित् प्रसङ्गः वर्तते रामायणे। तो तद्वत् कदाचित् शिंशपा, कदाचित् अशोकपुष्पे वह्नौ, चित्रवह्नौ अशोकपुष्पौ रक्ते यत् चित्रवते गन्ने, चित्र यदि वह्नि अग्नि इत्यस्य चित्रं क्वचित् स्यात् चेत् तत्र अशोकादौ, अशोकपुष्पादौ रक्ते वह्निकल्पना कदाचित् भवेदेव, ब्रह्मावरं स्यात्। किन्तु ये क्लृप्तं शिवं कल्पितम् इति यद्वा शिवे पृथिव्यादीनि कल्पितानि इति ये हि आशंका, ये तान् नौमि नाम ते देवानां प्रियाः। तेषां तर्कः ते दुराग्रहिणाः सन्ति, तेभ्यः बहु न विवदामः कृत्वा पञ्चाशीत्तमे किमस्ति? शिवतत्वे सानुभवे पश्यन्त्या न समानता। एतावता यः वैयाकरणात् केचन असन्तुष्टाः आसन्, यद्येभ्यः अस्माकं पश्यन्ति दशा खण्डिताः, तत्खण्डनाय न खण्डिताः, पश्यन्ति दशा अन्तर्वर्तिनी वर्तते। परमेश्वरस्य शक्तिसम्पृक्तस्य पराया परा वाची सम्पृक्तस्य प्रसरोन्मुखी काचित् अन्तर्वर्तिनी दशा पश्यन्ती वर्तते। वैयाकरणे ये पश्यन्ति परामता यदुक्तं तस्य खण्डनं एतावता द्वितीये आहनि कृतं। तो शिवतत्वे सानुभवे, सानुभवे पश्यन्त्या न समानता, पश्यन्त्या न समानता, शिवतत्वे सानुभवे पश्यन्त्या न समानता। अग्रे यतो पश्यन् न विकल्पकः। गान्धिकः अनन्तविध सुरभिद्रव्यान् सौगन्ध्यं यत्तया अनवधारणयन् अक्रमेण समवधारयन् नास्ते, तदा विश्वान् भावान् देशकालक्रमशून्यान् वाच्यवाचकात्मनः पश्यन् पश्यन् विकल्पः शिवो भवति। अहमित्येव पूर्णाहं भावेन येषां प्रकाशनात्। अहं अपि अविकल्पो यथा तथा ईश्वर पृथ्वीज्ञातो अवधार्यताम्। ईश्वर पृथ्वीज्ञायाः कक्षाः सन्ति अस्माकं गूगल क्लास इत्यस्मिन्। ईश्वर पृथ्वीज्ञायाः कारिकानां वृत्तीनां च ये तस्य अस्माभिः किन्तु आङ्ग्लभाषायां कृतं। यैः आङ्ग्लभाषा अधिगन्तुं शक्यते, आङ्ग्लभाषा माध्यमेन ते ततः अधिगन्तुं शक्नुवन्ति। यथा अहं परामर्शवान् अपि अविकल्पो शिवः, तथा ईश्वर प्रत्यभिज्ञातो अवधार्यताम्। गान्धिकस्य अन्यस्य च तुल्ये गन्धानां यत्तया अनुभवे गान्धिकस्य गन्धा मोदवत्तया अन्यस्येव तु शून्यस्य एव। गान्धिकस्य गन्धामोदवत्, गान्धिकः स्वयं गन्धान् अन्यान् जिघ्रावयति, स्वयं अन्यस्येव तु तत्शून्यस्येव। अनेन गान्धिकस्यैव गन्धामोदवत्, गान्धिक एव गन्धानां यत्तया अनुभवे गान्धिकस्य एव गन्धामोदवत्।
अन्यस्य तु तत्शून्यस्यैव यो गन्धाभावः अन्ये जानन्ति गान्धिक एव गन्धान् विविच्य जानन्ति परिचिनोति अनेन विश्वनिर्भरता समर्थिता तावन्मात्रे अयं दृष्टान्तः विश्वनिर्भरता शिवस्य विश्वनिर्भरता अनेन गान्धिकदृष्टान्तेन अनेन प्रस्तुतं सत्यानि स्वात्मरूपाणि पश्यतो न समानता पश्यन्त्यथो शिवावस्था क्रियाफल समाप्तता इति श्वः सदाशिव दशयोरपि न पश्यन्त्या समानता सदाशिव अनेन विद्यारण्यमुनीश्वरेण पश्यन्ति इति ईश्वरदशा पश्यन्त्याम् ईश्वरदशा भवति ईश्वरः प्रलय सुषुप्ति साक्षिणी दशा ईश्वरात्मिका सा एव पश्यन्ति वाक् इति नृसिंहतापिनी दीपिकायां पश्यन्ति ईश्वरदशा संबंधिनी और इच्छाशक्त्यात्मिका इति प्रतिपादितम् अत्र अनेन सदाशिव आत्मिका और ज्ञानदशा संपर्कवती पश्यन्ति इति प्रतिपादितम् अनेनैव वैयाकरणाः असन्तुष्टाः सन्ति वैयाकरणे अपि ये वेदाङ्गव्याकरणं विच्छन्ति हरि कैयटादयः ते पश्यन्ति परिमिताः सन्ति तेषां वाक् पश्यन्ति परिमिता भवति और ये आगमिकाः यथा नागेशभट्टः तेभ्यः चत्वारि वाक् परिमिता पदानि तत्र परावाक्येव अन्यतमा सा च शक्तिरूपा सा च परमेश्वर अविनाभेद भावा इति प्रतिपादितम् तो अलम् ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे विधतपीडभूषं दक्षिणामूर्तिमीडे दधतमुरुगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने नमः शिव ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे येन कस्यचित् विप्रतिपत्तिः शङ्का वा स्यात् स्वामिपादाः मे प्रणमामि स्वामिपाद श्रीचरणेषु प्रणमाः नारायण स्वामिपादाः मे अपराधः क्षन्तव्यः यतोहि अहं मन्दतया पृच्छामि अस्य पृथिव्याः शिवत्वमस्ति तर्हि शास्त्रेषु प्राणप्रतिष्ठादिरूपेण कथं कल्पना क्रियते अस्मिन् जीवः न्यासादिकं क्रियते वस्तुतः शिवत्वं सर्वात्मकम् अस्त्येव तथापि शास्त्रैः कथं पुनः तत्र शिवत्वं स्थाप्यते ये वस्तुतः यः शिवत्वं भवति तत्र यस्य कस्यापि बुद्धिगोचरः दृग्गोचरः यद्वा भावनागम्यः न भवति यतोहि शिवत्वे सति अपि शिवत्वं तत्र जनैः साधारणतया नानुसन्धीयते तु जानन्ति एव अशिवत्वव्यावर्धनाय यथा पार्थिवेश्वर पूजादौ ये तत्र कल्पना और कृप्ति इत्यनयोर्भेदः विविच्य उक्तं सोमानन्दपादेन तो सर्वो जनाः यदि शास्त्रोक्तविधानेन अशिवत्वकल्पना शिवस्य सर्वव्यापकत्वं ततः प्राणप्रतिष्ठा विधौ जडत्वम् अशिवत्वं तत्र व्यावर्तनाय एव प्राणप्रतिष्ठा क्रियते इत्येव प्राणप्रतिष्ठायाः उपयोगिता वर्तते वस्तुगत्या तु शिवः अस्त्येव किन्तु तत्र शिवत्व अन्यत्रापि मृत्पाषाणादौ असंस्कृतप्रतिमादौ मृत्पाषाणादौ अपि शिवत्वं यावत्तु वरीवर्ति तत्र शिवत्वे विचारः नास्ति सर्वत्र तु शिवस्य समर्चा शिवबुद्ध्या विधातुं न शक्यते वा सुनितैव स्वपाके च पण्डितानां घटना इत्यस्य तो पण्डितैः अस्यै अर्चत्व किं वर्तते अस्यै प्राणाः प्रतिष्ठन्तु अस्यै प्राणाः क्षरन्तु च अस्यै देवत्वमर्जायै मामहेति च कश्चन देवत्वमर्जायै देवत्वम् आधातुं देवत्वे सत्यपि आधातुं
सर्वव्यापकत्वे सति अपि यथा एकः दृष्टान्तः वर्तते, यथा सर्वव्यापकः विष्णुः शालग्रामशिलादौ अर्चितः नितरां प्रसीदति, बहु प्रसीदति। यदि सर्वत्र साधारणपाषाणादौ कश्चित् विष्णुबुद्ध्यार्चनां कुर्यात् तेन विष्णुः न प्रसीदति। एवमेव विधिवत् प्रतिष्ठापिते लिंगे यद्वा मृत्तिकायां तत् मृत्तिकायां यदि पार्थिवेश्वर इदानीं समर्च्यते, यदि यथापि तत्र कीटादिदूषणे सति भूयैव प्रत्यवायः भवति। कथं भवति? यतोहि सर्वव्यापकत्वस्य तत्र व्यवच्छेदकं भवति यथापि रुद्रापचारे सति। अतएव अवधानपूर्वकं मन्त्रपूर्वकं अंगुष्ठमात्रं शुद्धस्थलात् हृदायां मृत्तिकायां ईश्वरः स एव ईश्वरः यः ये सदाशिव शक्ति, सदाशिव ईश्वर शुद्ध विद्यादि दशायां प्रसृतः खट्त्रिंशत् तत्त्वात्मकः भूत्वा पृथिव्याद्याकारेण पृथ्वीं व्याप्नोति, पृथ्वी तत्त्वं व्याप्नोति, स एव शिवः तत्र समर्च्यते। अत्र तस्य कृते संस्कारादि अपेक्षा भवत्येव इत्येव पृष्टव्यम् आसीत्। इत्येव स्वामिपादः। अस्तु, प्रणमामि। नारायणः।